व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनगमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सुहृदयाः सज्जनाः एतस्य संस्कृतशौर्यमिति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य द्वितीयपादस्य विचारः चलति। तत्र पूर्वदिने तावत् अनिगन्तोञ्चतौ वप् प्रत्यये इति सूत्रस्य व्याख्यानं जातमासीत्। अद्य उपमानं शब्दार्थप्रकतावेव इत्यतः आरभ्य यथासमयं सूत्राणां व्याख्यानं भवितुमर्हति। तत्र अनिगन्तेञ्चतौ अप्रत्यय इति सूत्रविषये विचारपरम्परायां तत्र अनिगन्तवचनं किमर्थमिति चेत् अयणादिष्टार्थम् इत्युक्तं वर्तते। अयणादेशार्थम् एतस्यात् यदा यणादेशः न भवति तदा एतस्य सूत्रस्य प्रवृत्तिर्भवति। तेन एनानेन सूत्रेण स्वरविधानं जायते। प्रश्नः भवति यत्र यदा यणादेशः कदा न भवति, यतोहि इकाः अचिपरे यणादेशः भवत्येव, किन्तु कायमभूतावस्थावत्र भवति यत्र यणादेशः न भवति। एतद्विषये अत्र भाष्यकारः कथितवान् यदा शाकलं। तो शाकलम् इत्यस्य किं तात्पर्यं भवति? कथं भूताय एवं भूताय या अवस्था भवति यत्र इकाः अचिपरे यणादेशस्य प्राप्तिर्भवति तेन यणादेशः वार्यते। तथा भूतं शाकल्यस्य सूत्रं किमपि स्यात् तत्सूत्रं वर्तते इको सवर्णे साकल्यस्य ह्रस्वश्च। यतोहि इको सवर्णे साकल्यस्य ह्रस्वश्च इति यत् सूत्रं तत्र इकाः सवर्णे अचिपरे अत्र ह्रस्व विधानम् अर्थात् समुचित प्रकृति भाव विधानं विकल्पेन करोति। अतः तत्र यणः बाधा भवति इत्युक्तं वर्तते। तस्य समाधान विषयेपि कथितं यत् समासे शाकलं न भवति। यतोहि न समासे इति वार्तिकं वर्तते। न समासे इति सूत्रेण अत्र इको सवर्णे साकल्यस्य ह्रस्व समास विषये निषेधात् तत्र न प्रवर्तते। अतः समास विषये एतस्य प्रवृत्तिः भवितुमर्हति। एवं रूपेण एतस्य तादृशः विचारः तत्र सञ्जातः। एवमेव तस्मिन्नेव प्रसंगे तत्र यः विचारः तत्र अपरोपि आगतः। तत्र प्रसंगः वर्तते चित्स्वराद्धारिस्वरः इति वार्तिकस्य। पूर्वदिने यद्यपि एतस्य सर्वस्य व्याख्यानं जातमासीत् किन्तु किञ्चित् अत्र विचारणीयः यः विषयः स अत्र अद्य अपि उपस्थाप्यते। चित्स्वरात् हारिस्वरः भवति विप्रतिषेधेन। चित्स्वरः इत्यस्य किं तात्पर्यं भवति, हारिस्वरः इत्यस्य किं तात्पर्यं भवति इति विषयः अयं सम्यक्तया पूर्वदिने व्याख्यातः नासीत्, तथा पुनः अद्य उच्यते। अत्र हारि चित्स्वरस्य विधायकं शास्त्रं वर्तते चितः इति। अत्र चित् प्रत्यान्तः यः शब्दः सः अन्तोदात्तः भवति। अनेन एतस्य उदाहरणम् अत्र चलनः चोपनः इत्युक्तं वर्तते। अत्र युच् प्रत्ययः वर्तते। युच् प्रत्ययः चित् अस्ति, अतः अत्र अन्तोदात्तता अत्र सिद्ध्यति। हारिस्वर इत्यस्य तात्पर्यं भवति सप्तमी हारिणा। सप्तमी हारिणा धर्म्ये आहरणे इति सूत्रं वर्तते। एतस्य सूत्रस्य तात्पर्यं भवति यत् अत्र सप्तम्यन्तं यत् हारि शब्दः धर्मे परे तत्र आहरणे धर्मे परे आहरणे धर्मे परे तत्र
तत्र कार्यं भवति। किं कार्यं भवति? तत्र उदात्तं भवति, अन्तोदात्तता भवति। तो एवं अत्र विषयः अयम् उपस्थापितः भवति। यतो हि धर्मे अहरणे इति यत् सूत्रमस्ति तावत् तत्सूत्रम् अत्र किं कथयति इति पुनः कथयामि तावत्। तत्सूत्रं कथयति यत् सप्तम्यन्तं हारिवाचि यत् सप्तम यह यत् पदम तत् आद्युदात्तं भवति धर्मे परे। हारि इत्यस्य किं तात्पर्यम्? तो हारि इत्यस्य तात्पर्यं भवति देयं यः स्वीकरोति सा हारि। यः देयं स्वीकरोति स हारि उच्यते। धर्मे इत्यस्य किं तात्पर्यम्? तो धर्म्यम् इत्यस्य शब्दस्य आचार नीतं यद् देयं वस्तु भवति तत् किं भवति? तत् धर्म्यं भवति। यदा अत्र सूत्रे उदाहरणं वर्तते मुकुटे कार्षापणम्। तो मुकुटे कार्षापणम् इत्यत्र अत्र सप्तम्यन्तं हारिवाचि अर्थात देयं यः स्वीकरोति सः स्वीकरोति सः किमपि मुकुटम् अस्ति। मुकुटार्थं कार्षापणं भवति। तो अत्र मुकुटं यत् वर्तते तत् हारिवाचि भवति। कार्षापणं यद् वर्तते तद् धर्म्यम् अर्थात तत्र देयं यः धर्म्यम् अर्थात आचार नीतं यद् देयं वर्तते। तो एवं रूपेण अत्र मुकुटे इति यत् हारिपदं तत् आद्युदात्तं भवति अनेन सूत्रेण। एवमेव हले द्विपदिका इत्यत्रापि वर्तते। भाष्यकारः अत्र हारि इत्यस्य याज्ञिकाश्वः वैयाकरणहस्ति इति प्रयोगद्वयम् अत्र दत्तवान्। तत्र याज्ञिकाश्वः वैयाकरणहस्ति अत्र याज्ञिकाश्वः अत्र अश्वः याज्ञिकस्य कृते वर्तते। अत्र हारित्वेन अत्र यः देयं स्वीकरोति देयं यः अश्वः तस्य स्वीकरणं करोति कः? याज्ञिकः। अतः याज्ञिकशब्दः अत्र हारिपदेन उच्यते। देयं वस्तु किं वर्तते? अश्वः इति। अर्थात धर्मे अश्वे परे याज्ञिकः इति यत् पूर्वपदं तद् आद्युदात्तं भवति। एवं वैयाकरणहस्ति इत्यत्रापि बोध्यम्। एवं रूपतया एतस्य विचारः अत्र जातः। पितृगवः मातृगवः अत्र उभयोः प्राप्नोति अर्थात उभयोः प्राप्तिर्भवति। तत्र हारीश्वरः परत्वात् भवति। एवं रूपेण अत्र विचारः हारीश्वर विषये अथ च तत्र चिता इति सूत्रेण अन्तोदात्त विषये अयं विचारः समागतः। अपरो विचारः अयमेव कृतस्वरं हारीस्वरम् आदाय वर्तते। कृतिस्वर विधायकं सूत्रं वर्तते गतिकारकोपदात् कृत इति सूत्रमस्ति। गतिकारकोपदात् कृत इति यत् सूत्रं तत्सूत्रं तावत् अत्र यत् कृदन्तं पदं भवति। तो कृदन्त पद विषये एतस्य प्रवृत्तिर्जायते। एतत् सूत्रं कथयति यत् अत्र स कथयति गतिकारकोपपदात् परम यत् कृदन्तम्। तो एभ्यः कृदन्तं प्रकृतिस्वरं स्यात्। अर्थात गति उपपदकं कृदन्तं कारकोपपदकं यत् कृदन्तं तत् प्रकृतिस्वरं लभते इति सूत्रार्थः वर्तते। तत्रापि तत्पुरुषे एव न तु बहुव्रीह्यादिं। तेन प्रकारकः प्रहरणम् इत्यत्र अत्र गति गतेः परम अत्र कारकः वर्तते कृदन्तम्। अतः अत्र पूर्वपद प्रकृतिस्वरः भवति।
एवं प्रहरणमित्यत्रापि तथैव बोध्यम्। अत्रापि तत्पुरुषः यतो हि प्रकारकः इत्यत्र प्र इत्यस्य कुगति प्रादेय इत्यनेन समासः लित् स्वरेण यतो हि अणवुरु प्रत्ययः वर्तते लित् स्वरेण प्रत्यय पूर्वम् अत्र उदात्तं भवति। एवमेव अत्र प्रहरणमित्यत्रापि ल्युट् प्रत्ययत्रापि लित् इति वर्तते अत्रापि प्रत्यय पूर्वम् उदात्तं भवति। एवं रूपेण एतस्य समाधानं तत्र विहितमस्ति। हारिस्वरः स एव यस्य विषये पूर्वम् उक्तं सप्तमी हारिणा धर्म्ये हरणे इति सूत्रेण। तो एवं अत्र अनयोः सूत्रयोः एवं रूपेण स्थितिः वर्तते। अत्र यत् अत्र कृदन्तं कथं भूतं स्यात् तद्विषये उक्तम् अस्ति। अत्र गतिकारको पदात् कृत इत्यत्र कारकात् परम् अनप्रत्ययान्तं भाववचनं कर्मवचनम्। अनप्रत्ययान्तम् अत्र अनोभाव कर्मवचनः इत्यस्य सूत्रस्य तात्पर्यं वर्तते यत्र एतत् सूत्रं प्रवृत्तं भवति। अर्थात् नवाहरणप्रसिद्धो ज्ञापकः कृत्स्वरा बाधकत्वस्य इति यद्वार्तिकं वर्तते तदा अत्र कथितम् अस्ति नवा अर्थाभाव विप्रतिषेधेन किं कारणं हरणप्रतिषेधः ज्ञापकः कृत्स्वरा बाधकत्वस्य। हरणप्रतिषेधः ज्ञापकः कृत्स्वरा बाधकत्वस्य कृत्स्वरस्य अबाधकत्वस्य ज्ञापनं भवति। कथं यत् अहरणेति प्रतिषेधं स्यात् तज्ज्ञापयति आचार्यः न कृतस्वरः हारिस्वरं बाधते। अर्थात यत्र कृतस्वरस्य हारिस्वरस्य प्राप्तिर्भवति तत्र हारिस्वरः एव भवति कृत्स्वरः न भवति। यद्यपि एतस्य ज्ञापनेऽपि अत्र कथितं वर्तते तद् ज्ञापकं नास्ति अनुभावकर्मवचनः इति यत् सूत्रं वर्तते यतो हि कारकात् परम् अनप्रत्ययान्तं भाववचनं कर्मबन्धनं च अन्तोदात्तं भवति इति सूत्रार्थः तस्य भवति। तो एतत् सूत्रम् अत्र कथयति कृत्स्वरस्य अबाधः अनुभावकर्मवचनः इति सूत्रं वर्तते। तो बाधकं किल अयं बाधते अर्थात अत्र कृत्स्वरस्य बाधकं यत् हारिस्वरं तं बाधते इत्यर्थः। अत्र हारिस्वर अत्र हारिस्वरस्य बाधकः यत् कृतस्वरः तं बाधते। तो बाधकं किल अयं बाधते इति एवं रूपेण अत्र चिन्तितम् अस्ति। अग्रे तावत् अत्रैव विचारः वर्तते युक्तस्वरस्य कृतस्वरात् भवति विप्रतिषेधेन। युक्तस्वरः अर्थात युक्ते च इति सूत्रेण प्राप्तः यः स्वरः तत्र एवं उक्तं भवति समाहितः कर्तव्ये तत्परः युक्तः अत्र उदात्तः भवति। पूर्वम् उदात्तत्वं भवति तस्य पूर्वम् उदात्तं भवति। युक्तस्वरस्य अत्र युक्त इत्यस्य किं तात्पर्यं वर्तते तथा समाहितः कर्तव्ये तत्परः युक्तः भवति। यत्र समासः वर्तते तत्र कर्तव्ये तत्परः यः युक्तः भवति। तो युक्तस्वरस्य कृत्स्वरात् भवति युक्तस्वरस्य कृत्स्वरात् भवति विप्रतिषेधः अर्थात कृत्स्वरं प्रबाद्य कृत्स्वरं नाम गतिकारको पदात् इति सूत्रेण प्राप्तं कृत्स्वरं प्रबाद्य अत्र युक्तस्वरः भवति अर्थात युक्ते च इति सूत्रेण पूर्वम् उदात्तं भवति। युक्तिवाचने समासे गोवल्लभः अश्ववल्लभः अत्र युक्त यथा युक्त शब्दस्य तात्पर्य समाहितः कर्तव्ये तत्र युक्तः भवति। एवं उक्तम् अत्र तत्परः समाहितः कर्तव्ये तत्परः युक्तः भवति इत्युक्तं वर्तते। तत्र अत्र तावत् यथा गोसंख्यः पशुसंख्यः अश्वसंख्या इत्यादि उदाहरणानि। युक्तस्वरः गोवल्लभः अश्ववल्लभः इत्यत्र भवति। कृतस्वरस्य अवकाशः तत्र सः एव यत्र कृतस्वरस्य प्राप्तिर्वर्तते कुत्र प्राप्तिर्वर्तते यथा अत्र इद्मप्रवश्चनः पलाशशातनः इति कृतस्वरस्य अवकाशः वर्तते। अत्र गोसंख्या पशुसंख्या अश्वसंख्या इत्यत्र युक्तस्वरस्यापि प्राप्तिर्वर्तते कृतस्वरस्यापि प्राप्तिर्भवति किन्तु अत्र युक्तस्वरः कृतस्वरं प्रबाद्य विप्रतिषेधेन भवति इत्येवं रूपेण अत्र युक्तस्वरः भवति इत्युक्ते पूर्वपदम् आद्युदात्तं भवति इत्येवं रूपेण चिन्तनं पूर्वदिने सञ्जातं। तत्र सूत्राणि यतो हि स्वर विधायक सूत्राणां
अत्र महती स्थितिः भवति तत् पुनः पुनः तस्य कथनम् आवश्यकं भवति इति कृत्वा अद्य पुनः तद्विषये अत्र अस्माभिः विवेचनं कृतम्। अधुना उपमानं शब्दार्थप्रकृतावेव इति सूत्रविषये उच्यते। इदं सूत्रं तावत् किमर्थं प्रस्तौति एतद्विषये पूर्वं काशिकाकारः द्रष्टव्यः। काशिकाकारः अत्र कथयति यत् उपमानवाचि यत् पूर्वपदं शब्दार्थ प्रकृतौ एव ऋणन्ते उत्तरपदे आद्युदात्तं भवति। अर्थात ऋणन्ते उत्तरपदे परे उपमानवाचि यत् पूर्वपदं शब्दार्थ प्रकृतौ एव तत् आद्युदात्तं भवति इति सूत्रार्थः निष्पद्यते। अत्र तात्पर्यं किमस्ति? उपमानं नियम्यते। उपमानम् अत्र नियमितं भवति। यथा उष्ट्रकोशे उष्ट्रम् इव क्रोशति, ध्वांशम् इव रौति, खरं खरः इव नदति। उष्ट्र इव क्रोशति, ध्वांश इव रौति, खर इव नदति। एवं एतस्य स्वरूपं वर्तते विग्रहस्य। सुप्पजातो निस्ताच्छील्ये इति सूत्रेण अत्र णिन् प्रत्ययः भवति। णिन् प्रत्यये सति अत्र उष्ट्र क्रोशी ध्वांशरावी खर्नादि इत्यवस्था जायते। अत्र उपमानवाचि पूर्वपदं भवति उष्ट्रकोश इत्यत्र उष्ट्र इति, ध्वांशरावी इत्यत्र ध्वांश इति, खर्नादि इत्यत्र खर इति। शब्दार्थ प्रकृतिरत्र वर्तते। अत्र शब्दार्थः एव क्रोश तत्र नादः तेषां रावः तेषां शब्दः तेषां कीदृशः भवति एव शब्दार्थ प्रकृतिरेव अत्र वर्तते। एवं ऋणन्तम् उत्तरपदम् अत्र उष्ट्रकोश इत्यत्र क्रोशी इति, ध्वांशरावी इत्यत्र रावी इति, खर्नादि इत्यत्र नादि इति। तो एतेषु उत्तरपदेषु परतत्परेषु पूर्वपदेषु तत्र उष्ट्र इति, ध्वांश इति, खर इति एते सर्वाणि पूर्वपदानि अन्तोदात्तानि आद्युदात्तानि भवन्ति इत्येवं रूपेण सूत्रं प्रतिपाद्यते। उपमानग्रहणस्य पूर्वस्य च योगस्य विषयविभागार्थम् उपमानग्रहणम् अत्र किमर्थं कृतं वर्तते? तो अस्य पूर्वस्य च योगस्य विषयविभागार्थं यः पूर्वयोगः वर्तते। पूर्वयोगः इत्युक्ते इतः पूर्वं तत्र भवति णिनिः इति सूत्रमेव वर्तते। णिनि ऋणन्ते उत्तरपदे पूर्वपदम् आद्युदात्तं भवति इति तत् सूत्रमेव प्रतिपादयति। अत्र किञ्चित् नवीनं न स्यात् तर्हि सूत्रकरणमेव व्यर्थं स्यात्। ऋणिनि इति सूत्रेणैव पूर्वपदस्य आद्युदात्तायाः सिद्धत्वात्। अतएव अत्र सूत्रकारः अत्र उपमानम् अथ च शब्दार्थ प्रकृतौ एव इत्येवं रूपेण अत्र एतत् सूत्रम् अत्र कथितवान्। तेन अत्र विषय विभागार्थमेव एतत् सूत्रं वर्तते। उपमानग्रहणं तस्यैव पूर्वपूर्वस्य योगस्य अत्र विषय विभागार्थम् अत्र उक्तं वर्तते। शब्दार्थ प्रकृतौ किं? वृकवञ्ची वृकप्रेक्षी, वृकम् इव वञ्चति, वृक इव प्रेक्षते। यद्यपि अत्रापि उपमानवाचित्वं वर्तते किन्तु अत्र शब्दार्थ प्रकृतिर्नास्ति। एकत्र वञ्चनरूपं स्वरूपं वर्तते, एकत्र प्रेक्षणरूपं स्वरूपं वर्तते। शब्दार्थ प्रकृतिर्नास्ति। अतएव अत्र अनेन सूत्रेण कार्येण भवति, अपि तु णिनि सूत्रेण अत्र कार्यं जायते। अर्थात् पूर्वपदम् आद्युदात्तं भवति। प्रकृतिग्रहणं किमर्थं कृतं वर्तते? शब्दार्थ प्रकृतौ इति। तो प्रकृतिरेव यत्र उपसर्गनिरपेक्षा शब्दार्थः भवति। अर्थात धातु रूपा या प्रकृति यस्य यः मुख्यः अर्थः स च अर्थः उपसर्ग निरपेक्ष प्रतिपाद्यः भवति। यथा अत्र उष्ट्रकोशी ध्वांशरावी खरनादि इत्यत्र कृश धातुः रु धातुः नद धातुः एते सर्वेपि धातवः शब्दरूपम् अर्थं कथयन्ति। वृकवञ्ची प्रेक्षी यत्र वञ्जी इति वञ्चन रूपम् अर्थं, प्रेक्षी इत्यत्र प्रेक्षणं रूपम् अर्थं कथयति। अत्र प्रकृतिः अत्र उपसर्ग निरपेक्षा शब्दार्थः भवति, तत्रैव भवति। तेन किं भवति?
इयमाभूत गर्दभोच्चारः। अत्र यद्यपि उच्चारः शब्द स्वरूपम आयाति, शब्दार्थः भवति, किन्तु केवलं प्रकृत्या चर धातुना सह अर्थः नैव लभ्यते यदा यावत् उत इति उपसर्गस्य प्रयोगः न क्रियते। अतएव शब्दार्थ प्रकृति इत्युक्तं वर्तते। कोकिलाभिव्याहारी, कोकिलाभ्याहारी इत्यत्रापि विपूर्वक आंग पूर्वक या ह्री धातु सएव शब्दार्थम कथयति, केवलं ह्री धातु शब्दार्थम नैव कथयति। फलतः अत्रापि उपसर्ग विशिष्टत्वात् शब्दार्थ स्वरूप सत्वादपि अत्र प्रकृतेः तदर्थस्य अकथनात् अत्र अनेन सूत्रेण कार्यं न प्रवर्तते। अतः णिनीति सूत्रेण पूर्वपदम् आद्युदात्तं भवति। एवकार करणम् उपमानावधारणार्थम् अत्र शब्दार्थ प्रकृतावेव इति लिखितम्। उपमानं शब्दार्थ प्रकृतावेव इति सूत्रस्वरूपं वर्तते। अत्र एव करणं किमर्थं वर्तते? तो एवकार करणम् उपमानावधारणार्थम्, अर्थात शब्दार्थ प्रकृतौ उपमानम एव शब्दार्थ प्रकृतौ पूर्वपदम् आद्युदात्तं भवति, अन्यथा न भवति। शब्दार्थ प्रकृतौ तु उपमानं चाद्युदात्तं भवति। शब्दार्थ प्रकृतौ तु अनुपमानं, शब्दार्थ प्रकृति अत्र अनुपमानं भवति, उपमानम् आद्युदात्तं भवति। उपमानम् अत्र भवति पुष्पकोशे यत्र उष्टिति, ध्वांशराविति ध्वांशति, खर्णादिति खर्णादिति। एवमेव सिंह विनर्दी पुष्कल जल्पी अत्रापि तथैव बोध्यम्। एवं अत्र एतत्सूत्रस्य विषये अत्र विचारः समागतः। भाष्यदृष्ट्या अत्र विचारः क्रियते। भाष्यकारः एतद् विषये किं कथयति? भाष्यकारः कथयति पूर्वमेव तत्र उपमानमिति किमर्थम् इत्येव विचारयति। यत् अत्र उपमान इत्यस्य का आवश्यकता वर्तते, किमर्थम् अत्र उपमानपदम् इति तत्र दत्तम् अस्ति? भाष्यकारः कथयति शब्दार्थ प्रकृतौ एव इतीयति उच्यमाने पूर्वेण अतिप्रसक्तम् इति कृत्वा नियमोऽयं विज्ञायेत। शब्दार्थ प्रकृतौ एव इति, शब्दार्थ प्रकृतौ एव केवलम् एवमेव उच्यते। तदा किं स्यात्? पूर्वेण अतिप्रसक्तम्, अर्थात् ऋणिनीति सूत्रेणैव तत्र कार्यं स्यात् इति कृत्वा नियमोऽयं विज्ञायेत। अतः एतत् सूत्रं नियमसूत्रं स्यात्, विधिसूत्रं नैव स्यात्। शब्दार्थ प्रकृतौ एव इत्युच्यमाने पूर्वेण अतिप्रसक्तम् इति कृत्वा नियमोऽयं विज्ञायेत। तत्र को दोषः? इह न स्यात् पुष्पहारी फलहारी। उपमान ग्रहणे तु पुनः क्रियमाणे न दोषः भवति। तत्र इहापि स्यात्। पुष्पं हरति इति पुष्पहारी, फलं हरति इति फलहारी। अनेन सूत्रेण अन्यथा किं स्यात्? अत्र उपमानग्रहणे सिद्धते तत् शब्दार्थ प्रकृतौ एव णिनिः इति सूत्रं कार्यं कुर्यात्। यतोहि अत्र एतत् नियमसूत्रं स्यात्, सर्वत्र नियमं कुर्यात्। फलहारी पुष्पहारी इत्यत्र नैव प्रवृत्तिः स्यात्। तदा केवलं शब्दार्थ प्रकृतावेव एतस्य प्रवृत्तिः स्यात्। यदा उपमान ग्रहणं क्रियते तदा णिनिः इति सूत्रम् अत्र न प्रवृत्तं भवति। एतत् सूत्रं तथा नियमार्थं न भविष्यति, अपि तु विधिसूत्रं भविष्यति। तेन उपमान विषये तस्य सूत्रस्य प्रवृत्तिः स्यात्। सामान्य णिनि प्रत्ययान्ते उत्तरपदे परे तत्र णिनिः इति सूत्रस्य प्रवृत्तिः स्यात्। एवं रूपेण एतादृशः व्यवहारः अत्र कृतः वर्तते। एतदर्थम् अत्र उपमानग्रहणं करणीयम् इति भाष्यकारः प्रतिपादितवान्। पुनः अत्र प्रश्नः भवति, अथ शब्दार्थग्रहणं किमर्थम्? उपमानं प्रकृतौ एव इति यदुच्यमाने यः प्रसज्येत बृहवंची बृहप्रेक्षी। केवलम् एतदेव अर्थं स्यात्। उपमानं प्रकृतौ अर्थात् उपमानं यद् वर्तते प्रकृतौ तत्र केवलं शब्दार्थ प्रकृतौ न, शब्दार्थ इत्यस्य ग्रहणं न स्यात्। उपमानं प्रकृतावेव इत्येव सूत्रं स्यात्। तर्हि किं स्यात्?
वृक वंची वृक प्रेक्षी अत्र वृक इव वंचति वृक इव प्रेक्षति अत्र प्रकृत्या तादृशः अर्थः उच्यते किन्तु अत्र किमस्ति शब्दार्थ प्रकृतिर्नास्ति अतः एनेन सूत्रेण कार्यं भवतु न रहेत् अत्रापि प्रसक्तिः स्यात् एतस्य सूत्रस्य शब्दार्थ ग्रहणं यदा क्रियते तदा दोषः न भवति यतो हि शब्दार्थः तादृशः शब्दरूपः अर्थः अत्र न प्रवृत्तः भवति एकत्र वञ्चनरूपः एकत्र प्रेक्षणरूपः अर्थः भवति इति कृत्वा एतस्य प्रवृत्तिर्न भवति इति ज्ञायते। एवमेव प्रकृतिग्रहणं किमर्थं प्रकृतिग्रहणं शब्दार्थ प्रकृतिरेव यो नित्यं तत्र यथा स्यात् अर्थात् शब्दार्थ प्रकृतिरेव यत्र नित्यं तत्र नित्यं स्थितं स्यात् तत्रैव भवति। तत्र किं भवति कोकिलाभिव्याहारी गर्दभोच्चारी अर्थात शब्दार्थ प्रकृत्या एव शब्दार्थ तादृश न उच्यते उपसर्ग विशिष्टात् उच्यते तेन अभिपूर्वक आंग पूर्वक विपूर्वक आंग पूर्वक ह्री धातु एव तत्र शब्दार्थं कथयति। एवं गर्दभोच्चारी इत्यत्र उत्पूर्वक चर धातु तावत् तत्र शब्दार्थं कथयति। केवलं ह्री प्रकृत्या चर प्रकृत्या तादृशः शब्दार्थः नोच्यते इति कृत्वा एतत् सूत्रस्य एतन् विषये प्रवृत्तिर्न भवति। अथ एवकारः किमर्थः एवकार विषये चिन्तनं भवति नियमार्थः भवति उच्यते तस्य नैतदस्ति प्रयोजनमेव नास्ति सिद्धे विधि आरभ्यमाणः अन्तरेणैव एवकार नियमार्थः भविष्यति इदानीति सूत्रेणैव तत्कार्यं सिद्धम् आसीत् पुनः यत् उपमानं शब्दार्थ प्रकृतावेव इति सूत्रे केवलं उपमानं शब्दार्थ प्रकृतौ केवलं एतदेव सूत्रं स्यात् तदापि नियमार्थं भविष्यति। यत् उपमानं शब्दार्थ प्रकृति विषये तत्र पूर्वपदम् आद्युदात्तं भवति एवं भूतः अर्थः स्वयमेव सिद्धः स्यात् किमर्थम् एवकारेण इति शङ्का जायते इति प्रश्नः भवति। तदा उच्यते इष्टतः अवधारणार्थः इष्टस्यैव अवधारणं भवेत् न तु अन्यस्य यथैवं विज्ञायेत उपमानं शब्दार्थौ प्रकृतौ एव शब्दार्थ प्रकृतौ एव उपमानं पूर्वपदम् आद्युदात्तं भवति एवं नैव विज्ञायि उपमानमेव शब्दार्थ प्रकृतौ अर्थात् शब्दार्थ प्रकृतौ उपमानमेव आद्युदात्तं भवति एवं न भवति नियमः। कः नियमः भवति तत्र नियमः भवति तत्र उपमानं शब्दार्थ प्रकृतौ एव आद्युदात्तं भवति एवं रूपेण भवति। तत्र शब्दार्थ प्रकृतौ हि उपमानं च अनुपमानं च आद्युदात्तं इष्यते उभयोः आद्युदात्तता त्रिशता भवति तत्र उपमानं भवति अन्यत् न भवति यथा साध्यायी विलम्बताध्यायी अत्र न वर्तते यतोहि अत्र साधु शब्दः विलम्बित शब्दः तत्र उपमानं नास्ति इति कृत्वा तस्य प्रवृत्तिर्नैव जायते इति निश्चिते। तो एवं एतस्य सूत्रस्य विषये विचारः कृतः भाष्यकारेण। भाष्यकारः एतस्मिन् सूत्रे केवलं पदकृत्यमेव विचारितवान् किमपि अन्यत् विचारः नास्ति। कैयटादयः अपि किमपि नूतनम् अत्र न कथितवन्तः अतः केवलं तत्र भाष्यग्रन्थम् एव ते अनुमोदितवन्तः कैयटादयः इति ज्ञायते कैयट ग्रन्थं विद्युत् ग्रन्थं च विलोक्य अतः तस्य पृथक्तया विचारः तत्र न क्रियते अस्माभिः। अग्रे तावत् सूत्रं वर्तते दीर्घकाश तुष भ्राष्ट वटं चे इति सूत्रस्य तावत् व्याख्यानं करोति काशिकाकारः सः कथयति दीर्घान्तं यत्पूर्वपदम् तत्पूर्वपदं काश तुष भ्राष्ट वट इत्येतानि च अर्थात् दीर्घान्तं पूर्वपदं भवेत् अथवा काश इति तुष इति भ्राश इति वट इति एतानि च पूर्वपदत्वेन स्वीकृतानि स्युः तदा जे उत्तरपदे जे इति उत्तरपदे एतदानि आद्युदात्तानि भवन्ति यथा कुटीजः शमीजः अत्र कुटीजः इति कुटी शब्दः अत्र दीर्घान्तं पूर्वपदं वर्तते कुटीजः इत्यत्र कुटी इत्यपि दीर्घान्तं पूर्वपदं वर्तते
कुटीजः शमीजः इत्यत्र काशजः तुषजः भ्राष्टजः वटजः इत्यत्र तु काश तुष भ्राष्ट इत्यादि पूर्वपदानि सन्ति जो इति वर्तते अत्र तत्र कुट्याः जातः कुटीजः शम्याः जातः शमीजः काशात् जातः काशजः तुषात् जातः तुषजः भ्राष्टात् जातः भ्रष्टजः वटात् जातः वटजः जनेरडः तत्र अनेन अत्र ड प्रत्यय सप्तम्यां जनेरडः इति सूत्रेण अत्र ड प्रत्ययः सञ्जातः वर्तते तेन एतानि उदाहरणानि सिद्ध्यन्ति अत्र जे इति परे कुटी शमी काश तुष भ्राष्ट वट एतानि पूर्वपदानि सर्वाणि आद्युदात्तानि भवन्ति इति एतस्य सूत्रस्य अर्थः अत्र सम्पद्यते काशिकादृष्ट्या भाष्यकारः अत्र किं विचारयति तावत् कथयामः भाष्यकारः कथयति जे दीर्घान्तस्य आदिः उदात्तः भवति इत्येतस्मात् अन्त्यात् पूर्वं बहुवचः इत्येतद् भवति विप्रतिषेधेन अर्थात जे इति उत्तरपदे परे दीर्घान्तं यत् पूर्वपदं तस्य आदिः उदात्तः भवति इति एतत् सूत्रस्य अर्थः किन्तु अत्रैव अपरम् एकं सूत्रं वर्तते तत्सूत्रं किमस्ति तत्सूत्रम् अस्ति अन्त्यात् पूर्वं बहुवचः इति सूत्रं वर्तते तो अन्त्यात् पूर्वं बहुवचः इति यत् सूत्रं तत् सूत्रमत्र कथयति एतत् सूत्रस्य तात्पर्यं किं भवति यतोहि पूर्वं तात्पर्यं ज्ञातव्यं वर्तते अनन्तरं एतस्य विषये अत्र चिन्तनं करणीयम् अत्र एतद् विषये अत्र उच्यते पूर्वं एतत् सूत्रं कथयति यत् बहुवचः पूर्वस्य अन्त्यात् पूर्वं पूर्वपदम् उदात्तं जे उत्तरपदे यदा बहुवच भवति यदा द्व्यच भवति एकाच भवति पूर्वपदं तदा तु आदिः उदात्तः भवति किन्तु यदा बहुवच भवति त्रयः चत्वारः वा अचः भवन्ति यस्मिन् पूर्वपदे तत् किं भवति अन्त्यात् पूर्वः अत्र भवति उदात्तः इति एतत् सूत्रस्य तात्पर्यं वर्तते अन्त्यात् पूर्वं बहुवचः इति बहुवचः पूर्वस्य अन्त्यात् पूर्वं पूर्वपदम् उदात्तं जे उत्तरपदे इति सूत्रार्थः यथा उपसर्जः आमलकीजः एवं रूपेण तत्र उदाहरणानि दत्तानि सन्ति तो एतत् सूत्रं बहुवच विषये पूर्वविप्रतिषेधात् तत् सूत्रं प्रवर्तेत इति विचारः जायते अत्र भाष्यकारः कथयति जे दीर्घान्तस्य आदिः उदात्तः भवति इत्यस्य अवकाशः कुटीजः शमीजः अन्त्यात् पूर्वं बहुवचः इत्यस्य अवकाशः भवति उपसर्जः मन्दुरजः आमलकीजः बल्लभीजः इत्यत्र उभयोः प्राप्तिः भवति तत्र अन्त्यात् पूर्वं बहुवचः इत्येतद् विप्रतिषेधेन तात्पर्यं किं भवति दीर्घा अत्र एतस्य सूत्रस्य यत् तात्पर्यम् अर्थते दीर्घकाश तुष भाष्ट्रम बटे जे तो अत्र दीर्घ शब्दः यः वर्तते तेन द्व्यचः पूर्वपदस्यैव ग्रहणं भवति यतोहि काश तुष भ्राष्ट बट विषये तु न कापि चिन्ता वर्तते तात्पर्यमेवमस्ति यत् दीर्घ विषये ये यानि पूर्वपदानि दीर्घान्तानि तावत् द्व्यचः सन्ति तेषां तु अत्र ग्रहणं स्यात् किन्तु यानि पूर्वपदानि
अत्र किम सन्ति तत्र बहुवचः सन्ति तेषां तत्र विषये प्रवृत्ति न भवति। अतएव अत्र उच्यते तत्र परत्वात् अन्त्यात् पूर्वं बहुवचः इति सूत्रम् अबाधत्वात् परत्वात् तं बाधते इति भाष्यकारस्य यत् कथनं वर्तते तत् शोभनमेव। एतद्विषये न किमपि चिन्तनं केषामपि भिन्नतया वर्तते इति वक्तुं शक्यते। अग्रे सूत्रं वर्तते न भूतादिक संजीव मद्राश्मक न भूताधिक संजीव मद्राश्मक जलम इति सूत्रम्। एतस्य सूत्रस्य विषये पूर्वं काशिकाकारदृष्ट्या वयं विचारयामः। काशिकाकारः अत्र एतस्य सूत्रस्य विषये कथयति भूत अधिक संजीव मद्र अश्मन कच्चल इत्येतानि पूर्वपदानि अर्म शब्दे उत्तरपदे न आद्युदात्तानि भवन्ति। अर्थात आद्युदात्तस्य पूर्वपदस्य आद्युदात्तस्य विधानस्य खण्डनं करोति एतत् सूत्रम्। यथा भूतार्मम् अधिकारमं संजीवार्मम् एतानि अत्र उदाहरणानि दत्तानि सन्ति। अनोरस्मायाः सरसां जातिसंज्ञयोः इत्यनेन अत्र समासान्त प्रत्ययः भवति, तेन मद्रार्मम् इत्यादि एतानि उदाहरणानि अत्र सिद्धान्ति। अत्र अनेन स्वर विधानो न भवति। अत्र समासान्त स्वरस्य विधानं जायते, अर्थात् समासस्य सूत्रेण अन्त्यः उदात्तः भवति। अतएव अत्र काशिकाकारः वदति भूतार्मम् अधिकारमं संजीवार्मम् एतानि उदाहरणानि दत्तानि। अत्र मद्राश्म ग्रहणं संघात विगृहीतार्थम्, अर्थात् मद्र शब्दस्य अश्म शब्दस्य यद् ग्रहणं वर्तते तत्र उभयस्वरूपं भवति। अर्थात् संघार्थात् समस्त शब्दस्य विग्रहणं भवति, विग्रह भूतस्यापि ग्रहणं भवति। मद्रार्मम् अश्मार्मम्, तो मद्राश्मार्मम् क्षम्यतां अत्र संघात विगृहीता अर्थात् मद्राश्म इति तत्र समुदायस्यापि ग्रहणं भवितुमर्हति। केवलं पृथक् पृथक् अर्थात् मद्र इत्यस्य अश्म पृथक् पृथक्तयापि ग्रहणं भवितुमर्हति। तेन यदा संघात समुदायस्य ग्रहणं क्रियते तदा मद्राश्मार्मम् एवं रूपेण ग्रहणं भवति। यदा तत्र भिन्न भिन्न ग्रहणं क्रियते तदा मद्रार्मम् अश्मार्मम् इत्येव रूपेण ग्रहणं भवति इति। अत्र समासान्तोदात्तत्वं यथा पूर्वमस्माभिः उक्तं भवति। आद्युदात्त प्रकरणे दिवो दासादीनां छन्दसि उपसंख्यानं छन्दसि विषये या आद्युदात्त प्रकरणे अर्थात् पूर्वपदस्य आद्युदात्त प्रकरणे इति वक्तव्यम्। दिवो दासादिगण पठिताः ये शब्दाः वर्तन्ते तत्रापि आद्युदात्तता भवति। तेन दिवो दाशं बध्यश्वाय दासुषे, तो दिवो दाश इत्यत्र दिव शब्दः अत्र आद्युदात्तः भवति। तेन दिवश्च दाशे इति षष्ठ्या अलुक् वर्तते। अत्र दिवो दाशः इत्यत्र दिवः दाशः इति दिवो दासः दिवश्च दासे इति सूत्रेण अत्र षष्ठ्या अलुक् वर्तते। तो एवं एतत् सूत्रस्य विषये विचारः काशिकायां समागतः। अधुना वयं भाष्यदृष्ट्या विचारयामः। भाष्यकारः एतद्विषये किं कथयति। भाष्यकारः कथयति आद्युदात्त प्रकरणे दिवो दासादीनां छन्दसि उपसंख्यानं कर्तव्यम् एतदेव। अर्थात् दिवो आद्युदात्त प्रकरणे दिवो दासादि ये शब्दाः वर्तन्ते तो छन्दसि ते यद्यपि किमपि सूत्रं तादृशं नास्ति यत्र तेषां दिवो दासादि पठितानां तत्र पूर्वपदस्य आद्युदात्तत्व विधानं कुर्यात्। अतएव अत्र भाष्यकारः स्वयमेव अत्र वक्ति, अत्र वार्तिककारस्यापि कथनं नास्ति। अतएव एतत्तु भाष्यवार्तिकम् इति ज्ञातव्यं वर्तते। आद्युदात्त प्रकरणे दिवो छन्दसि उपसंख्यानं कर्तव्यं। दिवो दासाय गायत वध्यश्वाय दाशुषे। अत्र दिवो दाश इत्यपि पदं बध्यश्वा इत्यपि पदं तस्मिन् गणे पठितं वर्तते। अतः उभयत्र अत्र आद्युदात्तता भवति। तो एवं एतस्य सूत्रस्य विषये विचारः सञ्जातः।
अग्रे तावत् सूत्रं वर्तते अन्तः इति। अन्तः इति सूत्रविषये वयं विचारयामः। अन्तः इति सूत्रं किं करोति? अन्तः इति अधिकारसूत्रम्। इतः उत्तरं यद् वक्ष्यामः तत्र पूर्वपदस्य अन्तः उदात्तः भवति इति वेदितव्यम्। यतो हि अधुना यावत् पूर्वपदम् आद्युदात्तं भवति इति कथितम् आसीत्। पूर्वपदम् आद्युदात्तम् इत्येव अत्र स्वरूपं भवति। अत्र एतस्य विचारः पूर्वपदस्य आद्युदात्तस्य यः संजातः तत्र कस्मात् सूत्रात् आरब्धः इति पूर्वम् अस्माभिः अधुना पुनः तत्र विचार्यते। आदिरुदात्तः इति एकं सूत्रं वर्तते, यत्र पूर्वपदम् आद्युदात्तं भवति। तेन पूर्वपदस्य आदिः उदात्तः भवति इति आदिरुदात्तः इति सूत्रं वर्तते। तस्मादेव आदिरुदात्तः इति प्रवर्तते। अनन्तरम् अत्र पूर्वपदस्यापि अनुवृत्तिर् अत्र भवति। तेन पूर्वपदस्यैव आद्युदात्तः अत्र सिद्ध्यति। तत्र पूर्वपदविषये अत्र विचारः कस्मात् सूत्रात् आरब्धः यत् पूर्वपदस्यैव अत्र भवति स्वरूपम्, एतदपि विचारणीयं। यतो हि यादृशः प्रसङ्गः भवति तादृशमेव कार्यं भवति सूत्रैः। अतः तादृशविषयेपि अत्र चिन्तनं करणीयं भवति। कस्मात् सूत्रात् कस्य पदस्य अत्र अनुवृत्तिः क्रियते येन तादृशः अर्थः सूत्राणां निष्पद्यते इत्यपि विचारणीयं भवति। अत्र एतद्विषये अत्र यत् सूत्रं वर्तते यस्मात् पूर्वपदस्य अनुवृत्तिर्भवति तत् सूत्रं तदेव, अर्थात बहुव्रीहौ प्रकृत्याः पूर्वपदम्। बहुव्रीहौ प्रकृत्याः पूर्वपदम् इत्यस्मात् सूत्रादेव अत्र पूर्वपदम् इत्यस्य अनुवृत्तिः सर्वत्र जायते। तो पूर्वपदस्य अनुवृत्तिः सर्वत्र बहुव्रीहौ प्रकृत्याः पूर्वपदम् इत्यस्मात् सूत्रात् आदिः इत्यस्य आदिरुदात्तः इति सूत्रेण आदिरुदात्तः इत्यस्य अनुवृत्तिर्भवति। अधुना एतत् सूत्रं वर्तते अन्तः इति। अन्तः इत्यनेन अन्तः उदात्तः भवति। तत्रापि अन्तः उदात्तः भवति। कस्य अन्तः उदात्तः भवति इत्यपि विचारणीयं भवति। यतो अन्तः उदात्तः भवति किन्तु कस्य अन्तः भवति? तो अत्र पूर्वपदस्य अन्तः उदात्तः भवति। एतस्यापि अधिकारः उत्तरपदम् इति अग्रे तत्र सूत्रम् आगमिष्यति। ततः पूर्वम् एतस्य सूत्रस्य अधिकारः अत्र जायते। तत्र उत्तरपदवृद्धौ सर्वञ्च इति सूत्रम् अग्रे आगमिष्यति। ततः पूर्वं यावत् एतस्य सूत्रस्य अधिकारः वर्तते। अतः एतत् सूत्रं कथयति यत् पूर्वपदस्य यः अन्तः भवति तस्य सः उदात्तः भवति। तो वक्ष्यति सर्वं गुणकार्ष्ये। अत्र सर्वश्वेतः सर्वकृष्णः अत्र सर्वं गुणकार्ष्णे इत्यनेन अत्र गुण इति पदेन सर्वश्वेतः अत्र श्वेत इति शब्दः। तो सर्वं गुणकार्ष्णे इति सूत्रम्। अत्र सर्वशब्दः पूर्वपदम्। अत्र गुणवाची शब्दः अत्र वर्तते। अत्र श्वेत शब्दः एवं कृष्ण शब्दः। तो तस्मिन् परे अत्र भवति सर्वश्वेतः सर्वकृष्णः एवं तत्र सर्वमहान् इत्यत्र कार्ष्णे अर्थे वर्तते। एवं अत्र कार्यं जायते। तो इत्थम् एतस्य
विचारः काशिकाग्रन्थे समागतः। अन्तः इति सूत्रं सर्वं गुणकार्ष्णिक सूत्रद्वयस्य व्याख्यानम् अत्र भाष्यकारः करोति। सर्वग्रहणं किमर्थं गुणकार्ष्णे इत्युच्यमाने इहाय प्रसज्येत परम शुक्लः परम कृष्णः गुणकार्ष्णे इत्युच्य केवलम् उत्तमाज्ञे अर्थात् सर्व शब्दस्य ग्रहणं न चेत् स्यात् तर्हि परम शुक्लः परम कृष्ण इत्यत्राय प्राप्नोति। सर्वग्रहणे क्रियमाणे तु अत्र ग्रहणं न भवति। अतः ग्रहणं किमर्थं सर्वं कार्ष्णे इत्येव केवलम् उच्यते चेत् तर्हि सर्वसौवर्णः सर्वराजते अत्रापि स्यात् तत्र न भवेत् इति कृत्वा अत्र सर्वगुणकार्ष्णे इत्युक्तं वर्तते। गुणग्रहणे पुनः क्रियमाणे अत्र दोषः न भवति। एवमेव कार्ष्णग्रहणस्यापि प्रयोजनविषयचिन्तनं वर्तते। अथ कार्ष्णग्रहणं किमर्थं सर्वं गुणे इति केवलम् एतत्सूत्रस्वरूपं चेत् स्यात् तर्हि सर्वेषां श्वेतः सर्वश्वेतः अत्र स्यात्। अत्र कथं समासः कथं चात्र षष्ठी सुबन्तेन समस्यते। अत्र षष्ठी सूत्रे इति सूत्रेण अत्र समासः भवति गुणेन न। अतः अत्र प्रतिषेधः प्राप्नोति। एवं तर्हि अत्र किं करणीयम् अत्र गुणग्रहणमपि करणीयं कार्ष्णग्रहणमपि करणीयं। गुणग्रहणं यथा क्रियते तथैव कार्ष्णग्रहणम् अपि करणीयं। गुणात्तरेण समासस्तरलोपश्च गुणात्तरेण समासः वक्तव्यः तरलोप सर्वेषां श्वेततरः सर्वश्वेतः एवं रूपेण अत्र समासः करणीयः। इत्थम् एतस्यापि सूत्रस्य विषये अत्र विचारः वर्तते। अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं जयतु भारतम्।